आयुवो रक्षितारो दिवे दिवे देवानां भद्र सुमतिर्यजुयतां देवानां पुरातिरभिनो निवर्ततां देवानां गोसख्यमुपसेदिमापयन् देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वयानि विदा भूमहे वयं भगं मित्रमदितिं दक्षमस्त्रिलाम् अज्जमणं वरुणो सोमश्रीना सरस्वतीनः सुभगामयस्करत्त तन्नभात मय भुब्बातु भेखजन्तन्माता पृथिवी तत्पिता तद्ग्रावाणः सोमसुतमय भुवस्तदस्विना शृणुतं दक्षिणाजुवम् तमीशानं जगतस्तस्तु खस्पतिन्दियञ्जिन्वामवसे उमहे वयं पूखानो जथवेदस मसद्वृधे रक्षिता पायुरदब्धः स्वस्ताये स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वामरुतः वृष्णिमातरः शुभं जावानो विदधे भुजगमयः अग्निजिह्वामनवः सूरसख्यस विश्वेन देवा अवसागमन्निः भद्रं कर्णेभिः शृणुयामदेव भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुवाग्मुसस्तनूभिर्व्यसेमायिते वाहितं जदायुः शतमिन्नु शरद अन्तिदेव जत्रा नः शक्रजरसन्तनूनाम् पुत्रास जत्र पितरो भवन्ति मानम् मध्यारीरिखतायुर्गन्तोः आदितिर्द्यौरादितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा आदितिः पञ्चजना आदितिर्जातमदितिर्जनित्वम् द्यौः शान्तिरन्तरिक्षं शान्तिर्पृथिवी पितृपितामह प्रपितामह ज्योतिरत्न विद्यालंकार विद्याधर विद्याधर शान्ति सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः गणानां त्वा गणपतिगो हवामहे प्रियाणां त्वा प्रियपतिगो हवामहे निधीनां त्वा निधिपतिगो हवामहे वसो मम आहमजानि गर्भधमात्वमजासि गर्भधम् अम्बे अम्बिकें बालिके नमानयति कश्चन सस्त्यस्मकः सुभद्रिकां काम्पीलवासिनीम् ॐ श्रीमन्महागणाधिपतये नमः ॐ लक्ष्मीनारायणाभ्यां नमः ॐ उमामहेश्वराभ्यां नमः ॐ वाणी हिरण्यगर्भाभ्यां नमः ॐ शशिपुरन्दराभ्यां नमः ॐ मातापितृचरणकमलेभ्यो नमः
ॐ इष्टदेवताभ्यो नमः ॐ कुलदेवताभ्यो नमः ॐ ग्रामदेवताभ्यो नमः ॐ स्थानदेवताभ्यो नमः ॐ सर्वेभ्यो देवेभ्यो नमः ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः ॐ सुमुखस्सैकदन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजानन द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे सैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणि नमोस्तुते सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदिस्थो भगवान् मङ्गलाय तनो हरि तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेङ्ग्रियुगं स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजय येषामिन्दिवरस्यामो हृदयस्थो जनार्दनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानीतिर्मतिर्मम अनन्याश्चिन्तयन्तो मामे जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेम भवाम्यहं स्मृतेः सकलकल्याणं धाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिं सर्वेष्वारम्भकार्येषु त्रयस्त्रिभुवनेश्वराः देवादिसन्तु न सिद्धिं ब्रह्मेशा न जनार्दनः विश्वेशं माधवं धुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकर्णिकां वक्रतुण्ड